नमः सर्वेभ्यः श्री सरस्वती नमः। अस्माभिः एतावता स्वराणां विविधाः संज्ञाः दृष्टाः, यथा ह्रस्व, दीर्घ तथा प्लुतसंज्ञा। ततः तेषामेव स्वराणाम् उच्चारणविषये स्वरितः, अनुदात्तः, उदात्तः, उदात्त अनुदात्त स्वरितः इति प्रकारत्रयमपि अस्माभिः दृष्टः। ततः तेषामेव स्वराणाम् येषां ह्रस्वसंज्ञा, दीर्घसंज्ञा, प्लुतसंज्ञा अभूत्, येषां उदात्त अनुदात्त स्वरित इति संज्ञा अभूत्, तेषाम् एव पुनः अनुनासिक अननुनासिक इति प्रकारद्वयं भवति। ततः अनुनासिक अयं शब्दः नूतनतया आगतः। अनुनासिक इत्युक्ते किम्? अनुनासिक इत्युक्ते किम्? यदि अनुनासिकः स्पष्टीभवति तेन अनुनासिक अपि ज्ञायते चेत् अनुनासिकम् इत्युक्ते किम् इति चेत् सूत्रम् आयाति मुखनासिका वचनोनुनासिकः। कः तस्य अर्थः? तस्य अर्थः एवं स्पष्टीक्रियते, शेर् करोमि। दृश्यते खलु? तस्य सूत्रस्य अर्थं वदामि। एवं मुखसहित नासिकया उच्चार्यमाणः वर्णः अनुनासिकसंज्ञः स्यात्। सरलः अर्थः, मुख सहित विथ माउथ नासिकया यः वर्णः उच्चार्यते सः वर्णः अनुनासिक इति नाम्ना ज्ञायते। सरल। नाउ अयमेव भेदः तत्र भविष्यति। कुत्र? अनुस्वारः तथा अनुनासिके इत्यत्र। अनुनासिकार्थे मुखम् अपि अपेक्षितं, नासिका अपि अपेक्षिता, किन्तु अनुस्वार उच्चारणार्थं केवल नासिकया यः उच्चार्यते सः अनुस्वारः इति। अस्तु। अनुनासिकः इति ज्ञातश्चेत् अनुनासिक नाम किम्? यः अनुनासिकः नास्ति तादृशः स्वरः। अधुना तत्र नवभेदाः भविष्यन्ति। यस्य यस्य उपरि चन्द्रबिन्दि वर्तते सः स्वरः अनुनासिकस्वरः, तद् चन्द्रबिन्दिरहितस्वरः अनुनासिकस्वरः इति। तावता स्पष्टमासीत्। ततः सर्वेपि स्वराः, सर्वेपि नाम अ, इ, उ, ऋ, येषां वर्णानां, येषां स्वराणाम् 18 भेदाः भवन्ति। 18 भेदाः कथं? ह्रस्व, दीर्घ, प्लुत, पुनः उदात्त अनुदात्त स्वरित इति प्रत्येकस्य भेदः। ह्रस्वस्य उदात्त अनुदात्त स्वरित, दीर्घस्य उदात्त अनुदात्त स्वरितः, प्लुतः उदात्त अनुदात्त स्वरित इति 9 प्रकाराः। पुनः अनुनासिक इति भेदेन 18 भेदाः अ, इ, उ, ऋ येषां भवन्ति। लृवर्णस्य केवल 12 एव। तस्मात् लृवर्णस्य अथवा लृस्वरस्य दीर्घवर्णानाम् अभावः वर्तते, दीर्घभेदस्य अभावः वर्तते। तथैव येषाम् अपि ह्रस्व अभावात् 12 एव प्रकाराः। ए इत्यस्य ह्रस्व एव प्रकारः नास्ति इति कृत्वा दीर्घ तथा प्लूतः इति स्वीकर्तव्यम्। अस्तु, एवं एतावता तु स्पष्टं। ततः सवर्णसंज्ञां विदधाति इदं सूत्रं, संज्ञासूत्रं वर्तते। सवर्णम् इत्युक्ते किम् इति चेत् तुल्यास्य प्रयत्नं सवर्णं। तुल्य इत्युक्ते समानम्, आस्यम् इत्युक्ते स्थानं, प्रयत्न इत्युक्ते एफर्ट्स्। तुल्य, आस्य, प्रयत्न। यस्य प्रयत्नः, यस्य स्थानं समानं, ते परस्परं सवर्णीयाः, तेषां सवर्णसंज्ञा भवति इति अर्थः। तस्य एव सूत्रार्थं प्रति गच्छामः। ताल्वादिस्थानम् आभ्यन्तरप्रयत्नः च इति एतद्वयं
एतद्वयं नाम किं? स्थानं तथा अभ्यन्तरप्रयत्नम्। अत्र बाह्यप्रयत्नः न स्वीकृतः, आभ्यन्तरप्रयत्नः स्वीकृतः। यस्य स्थानं समानम् अभ्यन्तरप्रयत्नश्च समानः ते एव परस्परं सवर्णीयाः भवन्ति इति सरल अर्थः। अ तथा आ एतेषां स्थानं समानं, कण्ठस्थानीयः वर्णः इति कृत्वा अ आ इति सवर्णीयाः भवन्ति। तेषां कण्ठस्थानं समानं, तेषां प्रयत्नः अपि समानः, विवृत्तस्वराणाम् इति। अस्तु, रुवर्णः वस्तुतः मूर्धन्यः, लृवर्णः दन्त्यः। स्थानं साम्यं नास्ति, तत्र स्थानसाम्यं नास्ति चेत् तत् सवर्णीयं न आसीत् पाणिनीयमते। वार्तिककाराः वदन्ति न एवं न वदन्तु, तत्र तस्य उपयोगः अग्रे कृत्वा भवति इति कृत्वा लृ ऋ लृ वर्णयोः मिथः, मिथः नाम पेयर्, सावर्ण्यं वाच्यं। ऋ तथा लृ, दे बोथ आर सवर्णिस्, so it should be included in sutra. So even though their sthanam is bhinna, but they are still savarna. That is the meaning of vartika. So whenever something comes in bracket, that is called vartika. Okay, this will be written by Katyayani. So according to him, he says, he adds that tulyasya prayatnam is savarnam is fine, but ru and lru, they both are savarnis, that should be included. That way he explains. Okay, so now sthana vishay asmabihi patitam. अकुह विसर्जनीयानां कंठः अ इति कथनेन अष्टादश अकारस्य भेदाः, कु इति कथनेन क ख ग घ ङ इति वर्णाः, तथा विसर्जनीयानां, विसर्जनीयः इत्युक्ते विसर्गः, विसर्गस्य अपरं नाम विसर्जनीय इति। एतेषां सर्वेषां वर्णानां स्थानं किम् इति चेत् कण्ठः। तथैव इचुयशानां तालु इ इति कथनेन अष्टादश भेदाः, चु इति कथनेन च छ ज झ य, तथा य श इति वर्णानां तालु इति स्थानं, ते सर्वेपि तालव्याः वर्णाः इति उच्यन्ते। अग्रिमं ऋटुरषाणां मूर्धा, ऋ तेषाम् अष्टादश भेदाः, टु इति कथनेन ट ठ ड ढ ण, र मूर्धन्य षकारः इत्येषां सर्वेषां स्थानमस्ति मूर्धा इति कृत्वा ते सर्वेपि मूर्धन्यः वर्णाः इति उच्यन्ते। अस्तु, अग्रिमं लृतुलसानां दन्ताः, लृ लृ स्वरः येषां द्वादश भेदाः भवति, यस्य द्वादश भेदाः भवन्ति। तु इति कथनेन त थ द ध न, ल प्लस् स इत्येषामपि तत्र स्वीकारः, तेषां स्थानं किम् इति चेत् दन्ताः। दन्ताः बहवः इति कृत्वा बहुवचनं तैः प्रयुक्तं। दन्ताः ते दन्त्यवर्णाः सन्ति। अस्तु, अग्रिमम् उपूपद्भाणीयानाम् ओष्ठौ, उ इति कथनेन सर्वेपि नाम उकारस्य सर्वेपि भेदाः स्वीक्रियन्ते। पु इति कथनेन, रस्वपु इति कथनेन प प ब भ म, तथा उपध्मानीयः, उपध्मानीयम् अग्रे तस्य विषये कथ्यते। उपध्मानीय सा संज्ञा अपि अस्माभिः पठिता। अस्तु, उपध्मानीय इत्युक्ते किं? संक्षिप्ततया यदा विसर्गस्य पुरतः प फ आयाति, सः विसर्गः उपध्मानीयः इति नाम्ना ज्ञायते। तस्य अपि का संज्ञा भवति इति चेत् तेषां सर्वेषां वर्णानां स्थानम् अस्ति ओष्ठम्। ओष्ठौ इति स्थानम्, ओष्ठद्वयम् इति कृत्वा द्विवचनम्, ओष्ठौ इति स्थानं, ते ओष्ठ्यवर्णाः इति नाम्ना ज्ञायन्ते। ओष्ठ्यवर्णाः। यमङ्गणनानां नासिका च, वर्गस्य अन्तिमं यत् वर्णं भवति, अक्षरं भवति,
तस्य अनुनासिक संज्ञा भवति। नासिका इति उच्चारण स्थानं वर्तते। एदयितोः कंठतालु, एत् तथा ऐत् नाम एकारस्य तथा ऐकारस्य स्थानद्वयं, कंठ तथा तालु, कंठतालु इति। ओदौतोः कंठोष्ठम, ओत् औत् नाम ओकार तथा औकार इति अनयोः कंठोष्ठम इति स्थानं, कंठम तथा ओष्ठम। वकारः अपि तादृशः वर्णः यस्य स्थानद्वयं, वकारस्य दन्तोष्ठम। किमर्थं तत्? यदा सूत्रम् आयाति तदा स्पष्टीकरिष्यामि। द्वयं किमर्थं स्थापितं तद् वदिष्यामि अग्रे। अस्तु, अधुना जिह्वामूलीयस्य, जिह्वामूलं, जिह्वामूलीयः कः इति चेत् अक् अक् इति कखाभ्याम् अत्र तस्य व्याख्या क्रियते। जिह्वामूलीयस्य। अस्तु, जिह्वामूलीयं नाम जिह्वायाः मूलं, जिह्वामूलं तत् स्थानं वर्तते कस्य? जिह्वामूलीय विसर्गस्य। जिह्वामूलीय विसर्गस्य स्थानमस्ति जिह्वामूलम्। अस्तु, अनुस्वारस्य स्थानं किम् इति चेत् नासिका, केवल नासिका, कस्य? अनुस्वारस्य। अस्तु, एतावता स्थानविषये दृष्टम्। आस्यं, तुल्यास्यम् इत्यत्र तुल्य आस्यम्, आस्यं नाम स्थानम्, एतावता स्थानं दृष्टम्। अपरं भागम् अधुना पश्यामः। यत्नः, प्रयत्नः इति। सः यत्नः द्विधा, एकः यत्नः अभ्यन्तरः, अपरः बाह्ययत्नः। नाम अभ्यन्तर, तस्य भेदाः के इति चेत् आद्य पञ्चधा। आद्य नाम कः? अभ्यन्तर प्रयत्नः पञ्चधा भवति। तस्य पञ्चप्रकाराः विव्रियन्ते। स्पृष्ट, ईषत् स्पृष्ट, ईषत् विवृत, विवृत, संवृत, भेदात्। स्पृष्ट प्रथमः, ईषत् स्पृष्ट द्वितीयः, ईषद् विवृत तृतीयः, विवृत चतुर्थः, संवृत पंचमः। अस्तु, तस्मिन् विषये इतोपि अग्रे उच्यते। तत्र स्पृष्टं प्रयत्नं स्पर्शानाम्। स्पृष्टं प्रयत्नं केषां वर्णानां भवति इति चेत् स्पर्शानां। चेत् अधुना स्पर्शीयाः वर्णाः के चेत् तस्मिन् विषये साक्षात् अग्रिमां पङ्क्तिं प्रति गच्छामि। उच्यते कादयोः, कादयो नाम क आदयः, म अवसानाः स्पर्शाः। इतः अहं तत्सरामि। स्पर्शाणाम् अत्र अहम् आसम्। स्पर्शं नाम किं? स्पर्श्यवर्णाः के चेत् कादयो मावसानाः स्पर्शाः, तत्र कनेक्षन् वर्तते। स्पर्शीयाः वर्णाः के? यस्य आरम्भः क इत्यनेन भवति, यस्य अन्तः म इति पर्यन्तं भवति। नाम किं? क ख ग घ ङ च छ ज च ञ ट ठ ड ध न त थ द ध न प फ ब भ म एते सर्वेपि स्पर्शवर्णाः। अवगतम्? तेषां स्थानं किं? तेषां प्रयत्नः कः इति चेत् स्पृष्टप्रयत्नः। अस्तु, ईषत् स्पृष्टम् अन्तस्थानाम्। अस्तु, ईषत् लिटल, स्पृष्टस्तच् अन्तस्थानम्। अन्तस्थाः के इति प्रश्नः पुनः उदेति चेत् यणोन्तस्थाः। यण् प्रत्याहारे ये वर्णाः आगच्छन्ति, नाम किं? य, व, र तथा ल इत्येषां का संज्ञा इति चेत् अन्तस्थाः। एते सर्वेपि वर्णाः य व र ल अथवा य र ल व, ये सर्वेपि अन्तस्थाः। तेषां प्रयत्नः ईषत् स्पृष्टः अस्ति इति। ईषत् स्पृष्टम् अस्ति। अग्रिमम् ईषद् विवृतं। विवृत्तम् ओपन्, फुल्ली ओपन्। ईषत् नाम लिटल बिट ओपन। ओके, केषाम् उच्यते? ऊष्मनाम्। चेत् ऊष्म का के ऊष्मवर्णाः भवन्ति, के ऊष्मानः भवन्ति इति चेत् उच्यते
शलः उष्माणः। चेत् शलः के इति चेत् शशसर् हल् न श श स तथा ह इति चत्वारः अपि उष्माणः। तेषां प्रयत्नः कः इति चेत् ईषत् उष् अस्तु। चतुर्थं विवृत्तं स्वराणां। विवृत्तप्रयत्नः भवति स्वराणां, स्वराणां विवृत्तः प्रयत्नः भवति। चेत् स्वराः के इति चेत् च अचस्वराः। अचः नाम सर्वेपि अ इ उ ऋ लृ औ एते स्वराः भवन्ति। अधुना किञ्चित् भिन्नः विषयः। ह्रस्वस्य अवर्णस्य प्रयोगे संवृतम्। ह्रस्व अकारः यदा उपयुज्यते उच्चारणवेलायां तस्य संवृत्तं स्थानं भवति। किन्तु यदा प्रक्रिया जायमाना वर्तते, यदि वयं सन्धिं पश्यामः, सा तु प्रक्रिया वर्तते। एकस्थाने यन् स्यात्, प्रक्रियादशायां तस्य स्थानं भवति विवृतं, तावदेव। अस्तु, एतावता तैः अभ्यन्तरप्रयत्नः विवृतः। अधुना अग्रे वस्तुतः सूत्रार्थं किं? तुल्यास्य प्रयत्नं सवर्णं, स्थानं समानं भवेत्, तथा आभ्यन्तरप्रयत्नः समानः भवेत्। बाह्यप्रयत्नविषये किमपि तत्र चिन्तनं नास्ति, किन्तु प्रयत्न इति शब्दः सूत्रे स्थापितः, यद्यपि अर्थे आभ्यन्तरप्रयत्नः स्वीकृतः, किन्तु बाह्यप्रयत्नः अपि ज्ञातव्यः इति कृत्वा तस्मिन् विषये उच्यते बाह्यप्रयत्नः तु एकादशधा। तत्र बाह्यप्रयत्नः यः वर्तते तस्य एकादश प्रकाराः भवन्ति। एकादश अपि विवारः, संवारः, श्वासः, नादः, घोषः, अघोषः, अल्पप्राणः, महाप्राणः, उदात्तः, अनुदात्तः, स्वरितः इति। एते एकादश भेदाः सन्ति केषां? बाह्यप्रयत्नानाम्। अस्तु, तेषां समूहः अधुना क्रियते। समूहः कथम् उच्यते? खरः। खरः इत्युक्ते हार्ड कॉन्सोनेंट्स, हार्ड कॉन्सोनेंट्स, कठोरवर्णाः। तेषां बाह्यप्रयत्नः कः? तेषां बाह्यप्रयत्नः विवारः अपि, श्वासः अपि, अघोषः अपि। एकमेकं त्यक्त्वा गच्छामः। विवारः, श्वासः, अघोषः इति केषां? हार्ड कॉन्सोनेंट्स व्यञ्जनानाम्। अस्तु, अधुना एते किमर्थं त्यक्ताः? संवारः, नादः, घोषः किमर्थं त्यक्ताः चेत् अग्रे उच्यते हषः। हषः नाम मृदुव्यञ्जनानां, मृदुव्यञ्जनस्य किं? संवाराः, नादाः, घोषाः। तेषां बाह्यप्रयत्नः वर्तते संवारः, नादः, घोषः। अस्तु, एतादृशं षट् प्रकाराः समाप्ताः। अल्पप्राणः। अल्पप्राणः केषां बाह्यप्रयत्नः इति चेत् तद्विषये उच्यते। वर्गाणां पञ्चवर्गाः आसन्, कुचुटु तुपु एते पञ्चवर्गाः। तेषां प्रथमं, तृतीयं, प्रथमं वर्णम् अस्ति क ख ग ग ङ, सारी क च ट त प। तृतीयमस्ति ग ज ड ढ ब। पञ्चममस्ति यमङ्गणनम्। तेषाम् अल्पप्राणः इति, तेषां बाह्यप्रयत्नः अल्पप्राणः। वर्गाणां द्वितीयश्चतुर्थौ क ख ग घ ख क च ट त प, ख छ ठ थ फ तथा घ झ ढ ध भ इत्येषां, तथा श ष स ह महाप्राणः
येषां बाह्यप्रयत्नः एतेषां सर्वेषां बाह्यप्रयत्नः अस्ति महाप्राणः। अस्तु, एतावता तैः सर्वं समाप्तं। सर्वेषां स्वराणाम् उदात्तः अनुदात्तः स्वरितभेदः तु भवति एव, तत्तु पूर्वमेव अस्माभिः पठितम्। एतावता स्पष्टम्। अधुना पुनः नूतनं वदन्तु। So I have a quick question. What can you explain quickly what is vivara, samvara, shwasa? What's the difference? संज्ञाः वर्तन्ते तावदेव। Okay. हा। Okay. Thank you. अत्र पुनः तेषां संक्षेपेण समूहः अत्र वर्तते। क ख कचटतप खचटतप। कचटतप एते अल्पप्राणीयवर्णाः, ख छ ठ थ फ एते महाप्राणीयाः, किन्तु तेषां बाह्यप्रयत्नः विवारः, श्वासः, अघोषः एवं एतदपि अवगन्तव्यं। गजडदब एते अल्पप्राणीयवर्णाः, ङ ञ न न म एते अपि अल्पप्राणीयवर्णाः, तेषां स्थानं संवारः, नादः, घोषः। घ झ ढ ध भ महाप्राणः तेषां, संवार, नाद, घोष इति बाह्यप्रयत्नः। यरलव एते अन्तस्थाः, ते अल्पप्राणीयवर्णाः, संवार, नाद, घोषः इति तेषां बाह्यप्रयत्नः। श ष स इत्येषां एते महाप्राणीय, किन्तु तेषां बाह्यप्रयत्नः विवारः, श्वासः, अघोषः। इस बहुवचनम् उपयुज्यते चेत् विवाराः, श्वासाः, अघोषाः इति। हकारः महाप्राणः वर्तते, किन्तु तेषां बाह्यप्रयत्नः संवारः, नादः, घोषः। उदात्तानुदात्तस्वरिताः रहिताः आसन् चेत् सर्वेपि स्वराः उदात्त अनुदात्तभेदेन त्रिधा भवन्ति। अस्तु, अयं चार्ट् एवम् अवगन्तव्यं, कोष्ठकम्। तत्र हाफ् विसर्ग वित् क एण्ड् ख इति वर्णः गतपङ्क्तौ अख् अख् इति आसीत् खलु। इति कखाभ्यां प्राग् अर्धविसर्गसदृशः जिह्वामूलीयः। जिह्वामूली इति तत्र आगतं। जिह्वामूलीयस्य जिह्वामूलम् इति पङ्क्ति आसीत् गतपृष्ठे। तत्र जिह्वामूलीयशब्दः नूतनतया आगतः चेत् जिह्वामूलीयः कः इति चेत् अर्धविसर्गसदृशः, किन्तु केषां प्राक् यदि विसर्गः आयाति, यः अर्धविसर्गसदृशः वर्तते, कखाभ्यां प्राक् वर्तते, तस्य जिह्वामूलीयसंज्ञा भवति। अफ् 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 इति पफाभ्यां प्राक्, प फ इत्यस्मात् प्राक् यदि विसर्गसदृशः अर्धविसर्गसदृशः यदि दृश्यते, सः उपध्मानीयः इति अवगन्तव्यम्। एवं च अम् अह इति अम् अह इति अचः परौ अनुस्वार विसर्गौ। वस्तुतः अस्माभिः एवं पठितं पाठशालायां यत् अम् इति अनुस्वारः वर्तते, अह इति विसर्गः वर्तते। वस्तुतः तद् बिन्दुः, that part which is on the top of any vowel is called anuswara, not with akara. For pronouncing purpose, we need to put any swara. No need to put only a. So if there is a dot on top of any vowel, that dot is called anuswara. That way we should understand. Not is just for example. We can put also. We can put im also. In the similar way, aha. Only that dot we cannot pronounce without swara. That's why they put aha. Rather than putting aha, we can put any vowel. Right? Okay. So that achaha paraha यदि dot वर्तते चेत् तस्य अनुस्वार इति संज्ञा। यदि स्वरः पुरतः यदि टू डॉट्स वर्तन्ते, टू बिन्दु वर्तेते चेत् तस्य विसर्ग इति संज्ञा। एतावता स्पष्टं? यदि सन्देहाः चेत् पृच्छन्तु, नो चेत् अग्रे। I have a quick question, sir. So
the dot is clear. How does the Chandrabindu fit? Where does the Chandrabindu fit in? I know we have not covered it yet. So will it come in the future or? चंद्रबिंदु न न न अनुनासिक इति संज्ञा अस्माभिः दृष्टा मुखनासिका Hmm, वचनोनुनासिक correct. अनुनासिक चंद्रबिंदु means that, right? Okay. Anuswar is different and anunasik is different. Anuswara just Got went off. you. And anunasik means where you will find that chandrabindi. Like here we don't have example, right? No, it will come later. Fine. No worries. Thank you so much. So, रेवला कुत्रचित् आयाति तत् यमगणनम सगळ्याला चंद्रबिंदू ना तत्रापि विकल्पेन भवति अहं तद् आगच्छति तदा दर्शयामि वस्तुतः लेखनवेलायां तत् चन्द्रबिन्दि कुत्रचित् त्यज्यते यमंगळ सगळ्याच व्यंजनांना चंद्रबिंदी म्हणजे असू शकते का की काही ठराविकलाच असते सगळ्या स्वरांना सारे स्वरों को वस्तुतः चंद्रबिंदी लगा सकते क्योंकि उनके प्रकार द्वय किए हमने हाँ, right. सारे के सारे स्वर अनुनासिक रहेंगे सारे के सारे स्वर अनुनासिक रहेंगे अनुनासिक भी रहेंगे. व्यंजनों के साथ वैसे नहीं है व्यंजनों में यमंगणनम ये अनुनासिक वाले हैं प्लस य व ल एतेषां त्रयाणामपि विकल्पेन अनुनासिक द्वयम एक तो य ऊपर इसके साथ रहेगा चंद्रबिंदु एक विदाउट रहेगा तो आने वाला है वो विषय अनुनासिक अनुनासिक भेदेन यवला द्विधा अत्र या द्विधा यदि पश्यामः य ञ व व ल ल इति तेषां प्रकारद्वयं वर्तते यः अनुनासिक वाला यकारः अनुनासिक वाला यकारः ये वाला जो है वह अनुनासिक वाला अनुनासिक वाला एवं अवगन्तव्यम् अस्तु अधुना किं किम् अस्माभिः दृष्टं तद्दृष्ट्वा अग्रे सरामः स्थान तथा प्रयत्नः एतत् सर्वं दृष्टं स्थानं तथा काचन संज्ञा अस्माभिः पठिता ह्रस्व दीर्घ प्लुत उदात्त अनुदात्त स्वरित अनुनासिक तथा अनुनासिक अनन्तरं सवर्ण संज्ञा दृष्टा सवर्ण इत्युक्ते किं यस्य स्थान तथा प्रयत्नः समानः स परस्परं ते वर्णाः परस्परं सवर्णीयाः अधुना अग्रे यद्विषयः आयाति तस्य विषये किञ्चित् अधिकम् अवधानम् अपेक्षितम् अग्रिमेण सूत्रेण सवर्णवर्णीयानां ग्रहणं भवति सवर्णीवर्णीयानां कथम् इति चेत् किञ्चित् इदं सूत्रं तत्र किञ्चित् क्लिष्टं वर्तते तत्र सूत्रं पठामि एकवारम् अनुवदन्तु तस्य अर्थं वदिष्यामि अनुदित सवर्णस्य च प्रत्ययः अनुदित सवर्णस्य च प्रत्ययः अनुदित अन उदित सवर्णस्य च अप्रत्ययः अधुना अस्माकं मनसि प्रत्ययः इत्युक्ते किम् आङ्ग्लभाषायां प्रत्ययः इत्युक्ते suffix suffixes right after join no correct but here pratyaya does not mean suffix so let it be clear okay here pratyaya word is used for vidhanam okay that which is prescribed so that's how this that confusion arises उदाहरण for example ये इको यनचि में बहुत स्पष्ट होने वाला है तो अभी सिर्फ सूत्रार्थ समझ लेते हैं और उन्होंने प्रत्यय शब्द की व्याख्या कैसे की उसके लिए एक्सप्लेनेशन पहले दे रहे हैं प्रतीयते विधीयते इति प्रत्ययः प्रतीयते नाम किं यस्य विधानं क्रियते विधीयते यस्य विधानं क्रियते सः प्रत्ययः सूत्रे इको यनचि इकः स्थाने यन् स्यात्
अत्र विधानं कस्य वर्तते? इको यनचि अस्मिन् सूत्रे आदेशः रूपेण कः यण् विधीयते? यण् विधीयते यण् चेत् विधीयते। प्रत्ययः वर्तते, यण् प्रत्ययः इति तस्य प्रत्ययसंज्ञा। किन्तु अधुना पुनः सूत्रार्थं प्रति गमिष्यामि। प्रतीयते विधीयते इति प्रत्ययः, प्रत्ययः इत्युक्ते किं? स्पष्टं खलु? स्पष्टं खलु? अस्तु, प्रत्यय नाम यः प्रिस्क्रैब्ड् वर्तते, यस्य विधानं क्रियते, सः प्रत्ययः। सूत्रे वर्णः तत्र शब्दः कः अस्ति? अप्रत्ययः। अप्रत्ययः नाम किं? यस्य विधानं नास्ति, तस्मिन् विषये उच्यते अविधीयमानः अन्। अविधीयमानः अन्, अण् इति प्रत्याहारः, अण् प्रत्याहार, अण् प्रत्याहारे किं किम् आगच्छति? There are two ends actually, तो isn't अत्र it? द्वितीयः अण् स्वीकरोति। You. अत्र Okay. एव Hmm. अण् परेण नकारेण ग्राह्यं, तद्विषये उच्यते। अत्र नाम अस्मिन् सूत्रे यः अण् वर्तते सः परेण नकारेण ग्राह्यम्। अयून् ऋलृक् एओङ् ऐ Ayavarala. लन् एतावता। अस्तु, अविधीयमानः यः अण् पुनः उत् इत् येषाम्, उत् इत् नाम किं? कु चु टु तु पु, एते पाणिनि महर्षिणा तेषां संज्ञा कृता वर्तते। कु इत्युक्ते क ख ग घ ङ, तेषां क इत्यत्र तैः उ स्थापितः, सः उकारः इत् संज्ञां प्राप्नोति, तस्य लोपः भवति चेत् सः कः? तस्य इत् संज्ञा अस्ति इति कृत्वा उद् इत् उदित् इति तस्य नाम, अपरं नाम। यस्य उकारस्य इत्, सः उदितः। एवं स्पष्टम् एतावता। अस्तु, अधुना अप्रत्यय इत्यस्यापि अर्थः ज्ञातः। अप्रत्यय नाम अविधीयमानः। उदित् इत्यस्यापि अर्थः अवगतः। क इत्यत्र विद्यमानः य उ, तस्य इत् संज्ञा वर्तते, सः उदित् अस्ति। चकार इत्यत्र विद्यमानः उ, तस्य इत् संज्ञा वर्तते, सः उदित्। कु चु टु तु पु इत्यत्र विद्यमानः यः उ वर्णः, तस्य इत् संज्ञा नाम किम्? एते सर्वेपि उदितः वर्तन्ते। क ख ग घ ङ च छ ज झ ञ ट ठ ड ध न त थ द ध न प फ ब भ म इत्येषां सर्वेषाम् अपरा संज्ञा वर्तते, उदित् इति। ते सर्वेपि उदितः। अधुना सूत्रार्थं पुनः। अविधीयमानः यः अण् अपरे सूत्रे, अपरस्मिन् सूत्रे यस्य विधानं न कृतम् अस्ति, यः उदित् वर्तते, तादृशस्य सवर्णस्य संज्ञा भवति इति अर्थः। अवगतम्? स्पष्टतायै अहं पुनः श्व अस्य इतोपि स्पष्टीकरिष्यामि अवगमनार्थं। यदि अद्य स्पष्टं नास्ति पुनः पृच्छन्तु यदा समस्या आगच्छति चेत्। अस्तु, तदेव नाम अ इति अष्टादशानां संज्ञा। अ इत्यस्य अ इति कथनेन अष्टादश प्रकाराः स्वीक्रियन्ते। केन आधारेण इति चेत् अनेन सूत्रेण अन् उदित् सवर्णस्य च अप्रत्ययः इति सूत्रेण अ इति कथनेन अष्टादश भेदानां ग्रहणं भवति। उदाहरणं वदामि, तेन कदाचित् स्पष्टता आयाति। इको यनचि इत्यत्र यण् विहितः वर्तते, किन्तु इक् सः विहितः नास्ति आदेश इत्यादि रूपेण, इति कृत्वा सः अप्रत्ययः वर्तते, अविधीयमानः वर्तते। इति कृत्वा तत्र इ इति कथनेन अष्टादश अपि भेदानां स्वीकारः कर्तव्यः। इ उ ऋ लृ इति कथनेन सर्वेपि भेदाः आयान्ति। अवगतम्? अण् इति
विधीयमानः नास्ति कस्मिन् सूत्रे इको यनचि इत्यत्र इक् इति कथनेन। यदि स्पष्टं नास्ति चेत् अहम् इको यनचि इत्यत्र पुनः लिखित्वा अस्तु इति अष्टादशानां संज्ञा भवति। तथा इकार उकारौ तथा इकार उकारौ इ इति कथनेन अष्टादशभेदाः उ इति कथनेन पुनः अष्टादशभेदाः। तथा इकार उकारौ अस्तु। ऋकारः तु 30। यदा अहं ऋ इति वर्णं वदामि तदा 30 भेदाः नाम 30। हौ 30 इति उच्यते चेत् ऋ लृ अनयोः सवर्णसंज्ञा भवति। लृ इति वर्णस्य 18 भेदाः प्लस् लृ इति वर्णस्य 12 भेदाः। 18 + 12 सर्वे मिलित्वा 30। ऋ इति कथनेन सर्वेषां प्रकाराणां स्वीकारः कर्तव्यः एवं तस्य अर्थः। अस्तु। एवं लृकारः अपि यदा लृ इति वर्णः कथ्यते तत्रापि 30 स्वीकर्तव्याः इति। हाँ, प्रश्नः आसीत्। So my question was Rikaraha Trimshatah. So when they say Rikaraha is understood because we have already said that Ru and Ru are same, or हाँ, एवं लृकारः तथैव अवगन्तव्यः इति तेषाम् अभिप्रायः। oh, the next one says Evam Rikaro. Okay, thank you. एचो द्वादशानाम् ए इति कथनेन 12 भेदाः स्वीक्रियन्ते ह्रस्व अभावात्। तथा अनुनासिक अनुनासिक भेदेन अनुनासिक अनुनासिक भेदेन य व ल इति द्विधा। य इत्यस्य अनुनासिक प्रकारः अनुनासिक इति प्रकारः चेत् सः द्विधा वर्तते। य व अपि द्विधा ल अपि द्विधा। अस्तु। तेन अनुनासिकाः ते द्वयोः संज्ञा तेषां य व ल इत्येषां संज्ञाद्वयं भवति इति तस्य अर्थः। अस्तु। एतावता स्पष्टं स्यात्। यदि अत्र प्रश्नाः सन्ति चेत् निस्सन्देहेन श्वः पुनः सूत्रार्थं पश्यन्तु। निश्चयेन तत्र प्रश्नाः भवेयुः। अस्तु। श्वः प्रष्टव्याः। एतद्व्यतिरिक्तं किमपि प्रष्टव्यं वा? यदि यत्र यत्र अस्पष्टता दृश्यते चिन्तयन्तु, श्वः पृच्छन्तु। अस्तु। अत्र एवं 3 सूत्राणि अवशिष्टानि। श्वः संज्ञाप्रकरणं समाप्तिं यास्यति। ओम पूर्णमदः पूर्णमिदं पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम हरि ओम। श्वः पुनः मिलामः। धन्यवाद धन्यवादः धन्यवादः मेलिशा।